सर्वेभ्यः संस्कृतराकालोकाय स्वागतं। मित्राणि, इदानीं पहल्वान् मध्ये तीव्रवादिनः अस्मदीयानां मारणं कृतवन्तः इति वयं जानीमः। तत्र प्रपञ्चे सर्वे जनाः तेषां व्यतिरेकतां तु कुर्वन्ति एव, किन्तु टर्की इति एकः देशः, टर्की देशस्य उच्चरूपेण अस्ति अजर्बैजान् इति अपरः देशः, लघुदेशः। एतौ द्वौ देशौ भारतस्य व्यतिरेकतां प्रदर्शयन्तः पाकिस्तान देशस्य साहाय्यं कृतवन्तौ। एवमेव न, तेषां ड्रोन्स् आयुधानि अपि पाकिस्तान देशाय प्रेषितवन्तः, किन्तु पाकिस्तान जनाः मूर्खाः, ते ड्रोन् इत्यादीनाम् उपयोगं कर्तुमपि न शक्तवन्तः। तेन कारणेन ते एव आगत्य तेषां जनान् प्रेषयित्वा ते एव तत्र तेषाम् उपयोगमपि कृतवन्तः, ड्रोन् इत्यादीनाम् उपयोगं कृतवन्तः। अतः भारतीयाः बहवः तेषाम् उपरि बहु कुपिताः। तेन किं जातम् इत्युक्ते, प्रतिवर्षं तत्र टर्की देशान् प्रति बहवः भारतीयाः प्रवासार्थं गच्छन्ति, किन्तु ये प्रवासयोजनां कुर्वन्ति, प्रवासयोजकाः सर्वे मुक्तकण्ठेन निर्णयं स्वीकृतवन्तः, सुनिर्णयं स्वीकृतवन्तः। इतः परं भारतीयाः सन्दर्शनार्थं टर्की देशं प्रति न गच्छेयुः इति निर्णयः स्वीकृतः तैः। द्वितीयः विषयः, प्रतिवर्षं सेवफलम् इति वदामः, एप्पल् इति वदामः खलु, सेवफलं, तानि फलानि 400 लक्ष कोटिरूप्यकाणां तत्र फलानि आगच्छन्ति। तानि फलानि टर्कीतः भारतं प्रति आयान्ति विक्रयणाय। अस्माकं भारतीयव्यापारिणः निर्णयं कृतवन्तः, इतः परं टर्की देशतः सेवफलस्वीकरणमपि मास्तु इति निर्णयः तैः स्वीकृतः। अतः सर्वैः अवगन्तव्यः विषयः, टर्की देशः भारतस्य व्यतिरेकतानिमित्तं बहु प्रयत्नं करोति। अतः तेषां कृते बुद्धिमत्तारूपेण अस्मदीयाः समाधानं दत्तवन्तः। द्वितीयः विषयः, तत्र टैल्स् इति वदामः, टैल्स् व्यापारमपि सम्यक् अस्ति तेषाम्। उदाहरणार्थं मार्बल्स् इति वदामः, टर्की मार्बल्स् अपि बहु प्रसिद्धं वर्तते। राजस्थान जनाः यत् मार्बल् व्यापारं कुर्वन्ति, तत्र अत्यधिकतया 80% टर्की देशात् वयमेव स्वीकृत्य अत्र आगत्य व्यापारं कुर्मः, किन्तु इदानीं राजस्थानी व्यापारिणः अपि निर्णयं स्वीकृतवन्तः, इतः परं टर्की देशतः मार्बल् व्यापारं न कुर्मः, तान् निराकुर्मः इति निर्णयः जातः इति विषयः।